सिद्धकुञ्जिकास्तोत्रम्। ॐ श्रीशङ्कर उवाच। शृणु देवि प्रवक्ष्यामि कुञ्जिकास्तोत्रमुत्तमं यान मन्त्रप्रभावेण चण्डीजापः शुभ भवेत्। न कवचं नर्गलस्तोत्रं कीलकं न रहस्यकं न सुप्तं नापि ध्यानं च नन्यसो न च वर्जनम्। कुञ्जिकापाठमात्रेण दुर्गपाठं फलं लभेत्। अतिगुह्यतरं देवी देवानामपि दुर्लभम्। गोपनीयं प्रयत्नेन सोऽयनिरिव पार्वती। मारणं मोहनं वश्यं स्तम्भनोच्चाटनादिकं पाठमात्रेण संसिद्धेत् कुञ्जिकास्तोत्रमुत्तमम्। अथ मन्त्रः। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ ग्लौं ॐ क्लीं यों सः ज्वालय ज्वालय ज्वल ज्वल प्रज्वल प्रज्वल। ऐं ह्रीं क्लीं चामुण्डाय विच्चे ज्वलहं सं लं शं फट् स्वाहा। इति मन्त्र। नमस्ते रुद्ररूपिण्यै नमस्ते मधुमर्दिनि नमः कैटवहारिण्यै नमस्ते महिषार्दिनि नमस्ते शुम्भहन्त्रै च निशुम्भासुरहतिनि। जाग्रतं हि महादेवी जपं सिद्धं करस्व मे। ऐङ्करी सृष्टिरूपायै ह्रीङ्करी प्रतिपालिका क्लीङ्करी कामरूपिण्यै बीजरूपे नमोऽस्तु ते। चामुण्डा चण्डघाती च ऐकरी वरदायिनी बीज च भयदा नित्यं नमस्ते मन्त्ररूपिणी। धां धीं धूं दुर्जडे पत्नी वां भीं ओं भगधीश्वरी क्रां क्रीं क्रूं कालिका देवी सां सीं सुं मे शुभं कुरु। हों हुं हुङ्काररूपिण्यै झं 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 हनादिनी भ्रां ह्रीं ह्रूं भैरवी भद्रे भवान्यै ते नमो नमः। अं कं चं टं तं पं यं सं भीं धूं ऐं ह्रीं हं शं धिजाग्रं धिजाग्रं त्रोटय त्रोटय दीप्तं कुरु कुरु स्वाहा। पां पिं पुं पार्वती पुरना खां खीं खुं खेचरी तथा सां सीं सुं सप्तसती देव्य मन्त्रसिद्धिं कुरुस्व मे। इदं तु कुञ्जिकास्तोत्रं मन्त्रजागर्ति हेतवे अभक्तेनैव दातव्यं गोपितं रक्ष पार्वती। यास्तु कुञ्जिकया देवी हीनां सप्तसतीं पठेत् न तस्य जायते सिद्धिरारण्ये रोदनं यथा। इति श्री रुद्रयामले गौरीतन्त्रे शिवपार्वती संवादे कुञ्जिकास्तोत्रं सम्पूर्णम्।